अजितामृतयोगनिद्रिताच्युतशक्तिः स्वकृतातिमोहित द्युमुखे श्रुतिबन्दिगीततो भगवन् जागृहि जागृहेत्यधीट् नित्यो हि यस्य महिमानहिमानमेति सत्वं महेश भगवन्मघवन्मुखेड्य उत्तिष्ठतिष्ठदमृतैरमृतैरिवोक्तैर्गीतागमैश्च पुरुधा पुरुधामशालिन् भक्तेषु जागृहि मुदा हि मुदारभावम् तल्पं विहाय सविशेषविशेषहेतुः यः शेष एष सकलः सकलस्वगीतैस्त्वं जागृहि श्रितपते तपते नमस्ते दृष्ट्वा जनान् विविधकष्टवशान् दयालुस्त्र्यात्मा बभूव सकलार्तिहरोऽत्र दत्तः अत्तेर्मुनेः सुतपसोऽत्र फलं च दातुं बुद्ध्यस्व सत्त्वमिह यन्महिमानि यत्तः आयात्य शेषविनुतोऽप्यवगाहनाय दत्तोऽधुनेति सुरसिन्धुरपेक्षते त्वाम् क्षेत्रे तथैव कुरु संज्ञक एत्यसेद्धास्तस्थुस्तवाच मनदेश इनोदयात् प्राक् सन्ध्यामुपासितुमजोऽप्यधुनागमिष्यत्याकाङ्क्षते कृतिजनः प्रतिवीक्षते त्वाम् कृष्णातटेऽपि नरसिंहसुवाटिकायां सारार्तिकः कृतिजनः प्रतिवीक्षते त्वाम् गन्धर्वसंज्ञकपुरेऽपि सुभाविकास्ते ध्यानार्थमत्र भगवान् समुपैष्यतीति मत्वा स्थुराचरितसन्नियताप्लवाद्या उत्तिष्ठदेव भगवन्नत एव शीघ्रम् पुत्री दिवः खगगणान् सुचिरं प्रसुप्तान् उत्पातयत्यरुणगा अधिरुह्यतूषाः काषाय वस्त्रमपि धानमपावृणोद्यन् तार्क्ष्याग्रजोऽयमवलोकयतं पुरस्तात् शाटीनि भाभ्रपटलानि सुरेन्द्रकाष्ठा भागं यतीन्द्ररुरुधुर्गरुडाग्रजोतः अस्माभिरीश विदितो ह्युदितोऽयमेव चन्द्रोऽपि ते मुखरुचिं चिरगां जहाति द्वारेऽर्जुनस्तव च तिष्ठति कार्तवीर्यः प्रह्लाद एष यदुरेष मदालसाजः त्वां द्रष्टुकाम इतरे मुनयोऽपि चाह मुत्तिष्ठ दर्शय निजं सुमुखं प्रसीद एवं प्रबुद्ध इव संस्तवनादभूत्स मालां कमण्डलुमथोडमरुं त्रिशूलम् चक्रं च शङ्खमुपरिस्थकरैर्दधानो नित्यं स मामवतु भावितवासुदेवः अखण्डभूमण्डलाचार्य वैदिकधर्मप्रचारक योगमार्गप्रवर्तक अत्रिवरद अनसूयानन्दन परब्रह्मस्वरूप श्रीमद्दत्तात्रेयावधूतो विजयतेतरां विजयतेतरां विजयतेतमाम् ॐ सकलविद्यावारिधिपारग ऋतम्भरप्रज्ञापारमित शास्त्रविहिताचारविग्रह रचिताखिलदत्तवाङ्मय योगश्रीविलसितवदनाम्बुज गणेशरमाम्बानन्दन परमहंस परिव्राजकाचार्य दत्तात्रेयात्मक यतिवर श्रीमद्वासुदेवानन्दो विजयतेतरां विजयतेतरां विजयतेतमाम् ॐ समस्तजगदुत्पत्तिस्थितिप्रलयकारक
परब्रह्मा परावतार श्रीमद्रङ्गावधूतजनिपालनकारणभूता नानाविधक्लेशकलमेष्टमित्रमण्डलसहिता नारेश्वराश्रमभारधारणनिपुणा रङ्गराजभिक्षान्नपात्रपूरणप्रवणान्नपूर्णा जगन्मातृपदमवस्थिता पराम्बा श्रीमती भगवती रुक्माम्बा विजयतेतरां विजयतेतरां विजयतेतमाम्। ॐ अनन्तकोटिब्रह्माण्डनायक ज्ञानकर्मोपासनामार्गत्रयप्रवर्तक दकारादिदिव्यविद्याप्रदायक श्रीमद्दत्तात्रेयापरावतार श्रीविठ्ठलरुक्माम्बानन्दन यतिवर श्रीमद्भगवद्रङ्गावधूतो विजयतेतरां विजयतेतरां विजयतेतमाम्। मंगल
रक्षो मङ्गलायतनं हरिः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। अवधूतचिन्तन श्री गुरुदेव दत्त शान्तं योगीन्द्रवर्यं द्विजकुलतिलकं श्रोत्रियं ब्रह्मनिष्ठं दत्तात्रेयं स्मरन्तं जनहितनिरतं सच्चिदानन्दमग्नम् सिद्धं रेवातटस्थं निजपररहितं नित्यमत्तारूतं सन्तं नारेश्वरस्थं मथितकलिमलं पाण्डुरङ्गं नमामि। प्रातर्नमामि भगवन्तमनन्तमाद्यं सच्चित्सुखात्मकशिरस्त्रितयं दधानम् ऐश्वर्यवीर्ययश आदिभुजैर्लसन्तं तं देवमत्रिवरदं न ददत्त सर्वं सर्वात्मकं सकलवन्दितपादपीठं भक्तानुरूपधृतरूपमनेकमेकम् शान्तं सदेकनिलयं निलयादिहीनं तं भ्रात्यवातरशनं रसनातिगम्कम् यस्मिन्निदं जगदशेषमनुप्रवेष्टं वस्त्रे गुणा इव गुणातिगमप्रमेयम् वेदश्वभिः प्रतिदिनं बहुशोभमानं भूतैः श्मशानकुहरे तमतर्क्यलीलम् मायापतिं पतिविहीननिरस्तमायं यं योगी भोगी जटिमुण्डिन आस्तुवन्ति नेतीति वेदनिवहा खलु यत्र मूका कोऽहं स्तवेनु भगवन् प्रणतोऽस्म्यतो हि रङ्गेण विहितं स्तोत्रम् चतुश्लोकसमन्वितं यः पठेत् प्रातरुत्थाय तस्याह सुखदं भवेत्। पूर्णकरिता
ऊठने मूढ आलस्य निद्रा त्यजी समरिले श्रीहरि भाव भूख्या हे नरतनु कोटि पुण्ये करी मुक्ति लेने वरी करम फूट्या लाल वेची करी काच ले जम कपी विष्णु मुखी क्यम विषय खोड़े हे त्यागी सुर सिंधु मृगनीर्वासड़ भमे अमृत मुखी का गरल घोड़े अग्निघृत थी कदी शांत दीठो नथी वासना भोग थी नव विरामे हे वीर तिवारी थकी वासना दव शमे शांति सुख संयमे आप पामे एक थी एक मुवामती ज्या फरी पांच थी शीगति थाशे तारी हे चेत रे चेत जीव पेख शिव अंतरे भीति भव जे हरे मन मथारी वारी बुद्ध बुद्ध समी काय भंगुर घणी फूटता वार नव अल्प लागे हे काळ ठाडो शिरे आयु क्षण क्षण हरे वायदो वणिकनो त्यान चाले रायने रंक सौ माटी भेड़ा मळ्या कर्दमे जय कळ्या मूळ प्राणी हे जे नर जागिया भक्ति पंथे पड्या रंग शिव मा भळ्या विबुध ज्ञानी उठने मूढ आलस्य निद्रा त्यजी समरिले श्रीहरि भाव भूख्या हे नरतनु कोटि पुण्ये करी मुक्ति लेने वरी करम फूट्या ए मूळ संसारनु मूढ मन माकडू विषय वृक्षे भमे स्वेर घेलू नाठरे एक पल
એકથી અન્ય પર દોડતું દિવસને રાત મેલું અદ્રિકર પર ધરે અબ્ધિ શોષણ કરે અગ્નિ જ્વાળા ગળે સિદ્ધ કોઈ આભ મંડળ ઉડે આપ અમૃત કરે રાખ ચિંતામણી રત્ન સોઈ કેસરી કંઠ કોઈ ઘંટ જઈ બાંધતું નાગને નાથ ઘાલે મદારી સહેલ છે ખેલ સહુ એહ બાજી ગરી મન હરી બંધને સર્વહારી મત ગજરાજના દંત જીવતા સહે મકરની દાઢથી કાઢે મોતી એ અલ્પ મન આગળે દાળ સીજે નહીં ભલભલાની મતી ત્યાં રોતી હઠ અને રાજથી મંત્રલય સાજથી વ્રત જપાદી થકી કોઈ મથ તું એ તીવ્ર પોષણે ઇન્દ્રિયોમાંથી ઘણી સાધના ફરી ફરી કોઈ કરતું ધ્યાન અભ્યાસથી વિરતિ અસીધારથી નાદ સંધાનથી સુરતિ જોડે એ ગુરુતણી સેવથી ઈશની મેરથી મન તણા મૂળ તો દેહ તોડે એ ઉર્મી ઉઠે જરી બ્રહ્મ સાગર મહી ફેલતા ફેલતા નષ્ટ થાય એ વૃત્તિ ખેચરી કરી નામ રૂપ વિસરી રંગ રંગે હરી કો સમાય એ મૂળ સંસારનું મૂઢ મન માકડું વિષય વૃક્ષે ભમે સ્વેર ઘેલું એ નાઠરે એક પલ એકથી અન્ય પર દોડતું દિવસને રાત મેલું
है आप दिगंबरा दत्त करुणा करा तुझ बिना चैन नव काई पड़ तू गेह उद्योगमा जीत नव आठरे ब्रेहना दुख थी नीति रड़ तू खान ने पान मन झेर सम लागता वस्त्र विभूषणों प्रेत भूषा हे ऊंची अटारिने मेडी समशान बत शून्य खाबाध से भूत वेशा गाय बीण वाछड़ूं दीन जम बापड़ूं चंद्र बीण सूत की काली राती मात बीण तोक आक्रंदनो पार नभ तू बिना दुख थी पाट छाती काष्ठ थई पावड़ी पावनी तुझ बनू मृद बनी केश काला पखाड़ूं हे देह बाली बनूं भस्म भीति हरा अंग पर जो धरे तू कृपाळु उग थई व्याध थी देह विधावुआ अजिन थई बेसवा काम लागूं श्वान थई मंदिरे नित्य चौकी करूं दरश वीण आन नव काई मागूं हृदय मंचक करी साप राख्यो हरी प्रेम जल पाद थी पग धोऊं हे सत्य शौचादि पुष्पे करूं अर्चना बालिने काम क्रोध धूप देऊं वैत भोजन धरूं पेय अघ आगणूं रंग तांबूल मुख शुद्धि सारो दौड़ने दौड़ जोगी बरा श्रीधरा तुझ बिना जीवन लागे खारो हे आव दिगंबरा दत्त करुणा करा तुझ बिना चैन नव काई पड़ तू है गे हो जोगमा।
ઠરે બ્રેહના દુઃખથી નિત્ય રડતું. જે જે સ્થળે આ મન જાય મારું, તે તે સ્થળે સદ્ગુરુ રૂપ તારું. જ્યાં જ્યાં મૂકું મસ્તક હું ગુરો હે, ત્યાં ત્યાં પદ દ્વંદ્વ તારા જ સોહે. અવધૂત ચિંતન શ્રી ગુરુદેવ દત્ત. શ્રીમદ પરમ સદગુરુ શ્રી વાસુદેવાનંદ સરસ્વતી સ્વામી મહારાજ કી જય. ભગવતી રૂકમામ્બા માત કી જય. શ્રીમદ સદગુરુ શ્રી રંગ અવધૂત ગુરુ મહારાજ કી જય. ગુરુદેવ દત્ત, ગુરુદેવ દત્ત, ગુરુદેવ